ॐ नमः शिवाय। शिवस्तोत्रम्। निखिलभुवनजन्मस्थमभङ्गप्ररोहाः अकलितमहिमानः कल्पिता यत्र तस्मिन् सुविमलगगनाभे ईश संस्थेप्य निशे मम भवतु भवेस्मिन् भासुरो भावबन्धः। निहतनिखिलमोहे धीशता यत्र रूढा प्रकटितपरप्रेम्णा यो महादेवसंज्ञः। अशिथिलपरिरम्भः प्रेमरूपस्य यस्य प्रणयति हृदि विश्वं व्याजमात्रं विभुत्वम्। वहति विपुलवातः पूर्वसंस्काररूपः प्रमथति बलवृन्दं घूर्णितेवोर्मिमाला। प्रचलति खलु युग्मं युष्मदस्मत्प्रतीतं अतिविकलितरूपं नौमि चित्तं शिवस्थं। जनकजनितभावो वृत्तयः संस्कृताश्च अगणनबहुरूपा यत्र एको यथार्थः। शमितविकृतवाते यत्र नान्तर्बहिश्च तमः हरमीडे चित्तवृत्तेर्निरोधम्। गलिततिमिरमालः शुभ्रतेजः प्रकाशः धवलकमलशोभः ज्ञानपुञ्जाट्टहासः। यमिजनहृदि गम्यः निष्कलं ध्यायमानः प्रणतमवतु मम सः मानसो राजहंसः। दुरितदलनदक्षं दक्षजादत्तदोषं कलितकलिकलङ्कं कम्रकल्हारकान्तं। परहितकरणाय प्राणविच्छेदसूत्कं नतनयननियुक्तं नीलकण्ठं नमामः। निखिलभुवनजन्मस्थमभङ्गप्ररोहाः अकलितमहिमानः कल्पिता यत्र तस्मिन् सुविमलगगनाभे ईश संस्थेप्य निशे मम भवतु भवेस्मिन् भासुरो भावबन्धः। निहतनिखिलमोहे धीशता यत्र रूढा प्रकटितपरप्रेम्णा यो महादेवसंज्ञः। अशिथिलपरिरम्भः प्रेमरूपस्य यस्य प्रणयति हृदि विश्वं व्याजमात्रं विभुत्वम्। वहति विपुलवातः पूर्वसंस्काररूपः प्रमथति बलवृन्दं घूर्णितेवोर्मिमाला। प्रचलति खलु युग्मं युष्मदस्मत्प्रतीतं अतिविकलितरूपं नौमि चित्तं शिवस्थं। जनकजनितभावो वृत्तयः संस्कृताश्च अगणनबहुरूपा यत्र एको यथार्थः। शमितविकृतवाते यत्र नान्तर्बहिश्च तमः हरमीडे चित्तवृत्तेर्निरोधम्। गलिततिमिरमालः शुभ्रतेजः प्रकाशः धवलकमलशोभः ज्ञानपुञ्जाट्टहासः। यमिजनहृदि गम्यः निष्कलं ध्यायमानः प्रणतमवतु मम सः मानसो राजहंसः। दुरितदलनदक्षं दक्षजादत्तदोषं। रक्तदोषं कलितकलिकलङ्कं कम्रकल्हारकान्तं परहितकरणाय प्राणविच्छेदसूत्कं नतनयननियुक्तं नीलकण्ठं नमामः। निखिलभुवनजन्मस्थमभङ्गप्ररोहाः अकलितमहिमानः कल्पिता यत्र तस्मिन् सुविमलगगनाभे ईश संस्थेप्य नीशे मम भवतु भवेस्मिन् भासुरो भावबन्धः। निहतनिखिलमोहे धीशता यत्र रूढा प्रकटितपरप्रेम्णा यो महादेवसंज्ञः अशिथिलपरिरम्भः प्रेमरूपस्य यस्य प्रणयति हृदि विश्वं व्याजमात्रं विभुत्वं वहति विपुलवातः पूर्वसंस्काररूपः प्रमथति बलवृन्दं घूर्णितेवोर्मिमाला प्रचलति खलु युग्मं युष्मदस्मत्प्रतीतम् अतिविकलितरूपं नौमि चित्तं शिवस्थं। जनकजनितभावो वृत्तयः संस्कृताश्च अगणनबहुरूपा यत्र एको यथार्थः शमितविकृतवाते यत्र नान्तर्बहिश्च तमः हरमीडे चित्तवृत्तेर्निरोधं गलिततिमिरमालः शुभ्रतेजः प्रकाशः धवलकमलशोभः ज्ञानपुञ्जाट्टहासः यमिजनहृदि गम्यः निष्कलं ध्यायमानः प्रणतमवतु मम सः मानसो राजहंसः। दुरितदलनदक्षं दक्षजादत्तदोषं कलितकलिकलङ्कं कम्रकल्हारकान्तं परहितकरणाय प्राणविच्छेदसूत्कं नतनयननियुक्तं नीलकण्ठं नमामः। निखिलभुवनजन्मस्थमभङ्गप्ररोहाः अकलितमहिमानः कल्पिता यत्र तस्मिन् सुविमलगगनाभे ईश संस्थेप्य नीशे मम भवतु भवेस्मिन् भासुरो भावबन्धः। निहतनिखिलमोहे धीशता यत्र रूढा प्रकटितपरप्रेम्णा यो महादेवसंज्ञः अशिथिलपरिरम्भः प्रेमरूपस्य यस्य प्रणयति हृदि विश्वं व्याजमात्रं विभुत्वं वहति विपुलवातः पूर्वसंस्काररूपः प्रमथति बलवृन्दं घूर्णितेवोर्मिमाला प्रचलति खलु युग्मं युष्मदस्मत्प्रतीतम् अतिविकलितरूपं नौमि चित्तं शिवस्थं। जनकजनितभावो वृत्तयः संस्कृताश्च अगणनबहुरूपा यत्र एको यथार्थः शमितविकृतवाते यत्र नान्तर्बहिश्च तमः हरमीडे चित्तवृत्तेर्निरोधं गलिततिमिरमालः शुभ्रतेजः प्रकाशः धवलकमलशोभः ज्ञानपुञ्जाट्टहासः। यमिजनहृदि गम्यः निष्कलं ध्यायमानः प्रणतमवतु मम सः मानसो राजहंसः। दुरितदलनदक्षं दक्षजादत्तदोषं कलितकलिकलङ्कं कम्रकल्हारकान्तं परहितकरणाय प्राणविच्छेदसूत्कं नतनयननियुक्तं नीलकण्ठं नमामः। निखिलभुवनजन्मस्थमभङ्गप्ररोहाः अकलितमहिमानः कल्पिता यत्र तस्मिन् सुविमलगगनाभे ईश संस्थेप्य नीशे मम भवतु भवेस्मिन् भासुरो भावबन्धः। निहतनिखिलमोहेऽधीशता यत्र रूढा प्रकटितपरप्रेम्णा यो महादेवसंज्ञः। अशिथिलपरिरम्भः प्रेमरूपस्य यस्य प्रणयति हृदि विश्वं व्याजमात्रं विभुत्वं। वहति विपुलवातः पूर्वसंस्काररूपः प्रमथति बलवृन्दं घूर्णितेवोर्मिमाला। प्रचलति खलु युग्मं युष्मदस्मत्प्रतीतम् अतिविकलितरूपं नौमि चित्तं शिवस्थं। जनकजनितभावो वृत्तयः संस्कृताश्च अगणनबहुरूपा यत्र एको यथार्थः। शमितविकृतवाते यत्र नान्तर्बहिश्च तमः हरमीडे चित्तवृत्तेर्निरोधम्। गलिततिमिरमालः शुभ्रतेजः प्रकाशः धवलकमलशोभः ज्ञानपुञ्जाट्टहासः। यमिजनहृदि गम्यः निष्कलं ध्यायमानः प्रणतमवतु मम सः मानसो राजहंसः। दुरितदलनदक्षं दक्षजादत्तदोषं कलितकलिकलङ्कं कम्रकल्हारकान्तं परहितकरणाय प्राणविच्छेदसूत्कं नतनयननियुक्तं नीलकण्ठं नमामः। निखिलभुवनजन्मस्थमभङ्गप्ररोहाः अकलितमहिमानः कल्पिता यत्र तस्मिन् सुविमलगगनाभे ईश संस्थेप्य नीशे मम भवतु भवेस्मिन् भासुरो भावबन्धः। निहतनिखिलमोहेऽधीशता यत्र रूढा प्रकटितपरप्रेम्णा यो महादेवसंज्ञः। अशिथिलपरिरम्भः प्रेमरूपस्य यस्य प्रणयति हृदि विश्वं व्याजमात्रं विभुत्वं। वहति विपुलवातः पूर्वसंस्काररूपः प्रमथति बलवृन्दं घूर्णितेवोर्मिमाला। प्रचलति खलु युग्मं युष्मदस्मत्प्रतीतम् अतिविकलितरूपं नौमि चित्तं शिवस्थं। जनकजनितभावो वृत्तयः संस्कृताश्च अगणनबहुरूपा यत्र एको यथार्थः। शमितविकृतवाते यत्र नान्तर्बहिश्च तमः हरमीडे। चित्तवृत्तेर्निरोधम्। गलिततिमिरमालः शुभ्रतेजः प्रकाशः धवलकमलशोभः ज्ञानपुञ्जाट्टहासः। यमिजनहृदि गम्यः निष्कलं ध्यायमानः प्रणतमवतु मम सः मानसो राजहंसः। दुरितदलनदक्षं दक्षजादत्तदोषं कलितकलिकलङ्कं कम्रकल्हारकान्तं परहितकरणाय प्राणविच्छेदसूत्कं नतनयननियुक्तं नीलकण्ठं नमामः। निखिलभुवनजन्मस्थमभङ्गप्ररोहाः अकलितमहिमानः कल्पिता यत्र तस्मिन् सुविमलगगनाभे ईश संस्थेप्य नीशे मम भवतु भवेस्मिन् भासुरो भावबन्धः। निहतनिखिलमोहे धीशता यत्र रूढा प्रकटितपरप्रेम्णा यो महादेवसंज्ञः। अशिथिलपरिरम्भः प्रेमरूपस्य यस्य प्रणयति हृदि विश्वं व्याजमात्रं विभुत्वं। वहति विपुलवातः पूर्वसंस्काररूपः प्रमथति बलवृन्दं घूर्णितेवोर्मिमाला। प्रचलति खलु युग्मं युष्मदस्मत्प्रतीतम् अतिविकलितरूपं नौमि चित्तं शिवस्थं। जनकजनितभावो वृत्तयः संस्कृताश्च अगणनबहुरूपा यत्र एको यथार्थः। शमितविकृतवाते यत्र नान्तर्बहिश्च तमः हरमीडे चित्तवृत्तेर्निरोधम्। गलिततिमिरमालः शुभ्रतेजः प्रकाशः धवलकमलशोभः ज्ञानपुञ्जाट्टहासः। यमिजनहृदि गम्यः निष्कलं ध्यायमानः प्रणतमवतु मम सः मानसो राजहंसः। दुरितदलनदक्षं दक्षजादत्तदोषं कलितकलिकलङ्कं कम्रकल्हारकान्तं परहितकरणाय प्राणविच्छेदसूत्कं नतनयननियुक्तं नीलकण्ठं नमामः।